भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं सप्ततितमः सर्गः। कबन्धबाहुच्छेदः। तौ तु तत्र स्थितौ दृष्ट्वा भ्रातरौ रामलक्ष्मणं बाहुपाशपरिक्षिप्तौ कबन्धो वाक्यमब्रवीत्। तिष्ठत किं नु मां दृष्ट्वा क्षुधार्तं क्षत्रियर्षभम् आहारार्थं तु सन्तिष्टौ दैवेन गदचेतसौ। तच्छ्रुत्वा लक्ष्मणो वाक्यं प्राप्तकालं हितं तदा उवाचार्तिं समापन्नः विक्रमे कृतनिश्चयः। त्वां च मां च पुरातूर्णम् आदत्ते राक्षसादमः। तस्मादसिभ्यामस्याशु बाहुचिन्तावहै गुरु। भीषणोऽयं महाकायः राक्षसो भुजविक्रमः। लोकं ह्यतिजितं कृत्वा ह्यावां हन्तुमिकेच्छति। निश्चेष्टानावदो राजन् कुत्सितो जगतीपतेः। क्रतुमद्योपनीतानां पशूनामिव राघव। एतत् सञ्जल्पितं श्रुत्वा तयो क्रुद्धस्तु राक्षसः। विदार्यास्यं तथा रौद्रं तौ पक्षयितुमारभन्। ततस्तौ देशकालज्ञौ खड्गाभ्यामेव राघवम् अच्छिन्ततां सुसंहृष्टौ बाहू तस्यां सदेशतः। दक्षिणो दक्षिणं बाहुम् असक्तमसिना ततः। सिच्छेद रामो वेगेन सव्यं वीरस्तु लक्ष्मणः। सपपादमहाबाहुः छिन्नबाहुर्महास्वनः। कंच गांच दिशश्चैव नादयन् जलतो यतां। सनिकृतौ भुजौ दृष्ट्वा शोणितौ गपरिप्लुतः। दीनपप्रच्छ तौ वीरौ कौ युवामिति दानवः। इति तस्य ब्रुवाणस्य लक्ष्मणः शुभलक्षणः। शशंस राघवं तस्य कबन्धस्य महाबलः। अयम् इक्ष्वाकुदायादः रामो नाम जनैः श्रुतः। अस्यैवावरजं विद्धि भ्रातरं मां च लक्ष्मणं। मात्रा प्रतिहते राज्ये रामप्रव्राजितो वनं। मया सह चरत्येषः भार्यया च महद्वनम्। अस्य देवप्रभावस्य वसतो विजने वने। रक्षसापहृता भार्या यामिच्छन्ता विहागतौ। त्वं तु को वा किमर्थं वा कबन्धसदृशो वने। आस्येनोरसि दीप्तेन भग्नजङ्गो विचेष्टसे। एवमुक्तः कबन्धस्तु लक्ष्मणेनोत्तरं वचः। उवाच परमप्रीतः तदिन्द्रवचनं स्मरन्। स्वागतं वां नरव्याघ्रं दिष्ट्या पश्यामि वामहं। दिष्ट्या चेमौ निकृतौ मे युवाभ्यां बाहुबन्धनौ। विरूपं यच्च मे रूपं प्राप्तं ह्यविनयाद्यता। तन्मे शृणु नरव्याघ्र तद्वद शंसतस्तव। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे कबन्धबाहुच्छेदो नाम सप्ततितमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।